ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदं तत्तु जायते सर्वं जगदं तत्तस्थित्यते सर्वं जगदं तैले पश्यते सर्वं जगदं ते विद्यते त्वं भूमिरापो नलो नीलो नभः तत्त्वा देवात्मजाने त्वं गुणत्रयातीतः अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्तु नित्या त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ते नित्या त्वं ब्रह्मा त्वं विष्णु त्वं रुद्र त्वं इन्द्र त्वं अग्नि त्वं वायु त्वं सूर्य त्वं चन्द्रमा त्वं ब्रह्म भूर्भुवः स्वः वृणादि ब्रह्मचार्य वृणादि सदनन्तरम् अनुस्वारा परतरा अर्धेन्दुलसितां तादेऽनिरुद्धाम् एकट्टनस्वरूपाम् विकारपूर्वरूपाम् अकारो मध्यमरूपाम् अनुस्वारचान्तरूपाम् बिन्दुरुत्तारूपाम् नादासन्धानां सगुमिता सन्धिः शेषा गणेशविद्या गणकऋषिः गायत्री छन्दः श्रीमहागणपतिर्देवता।